गृहे पुलगभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुहुर्विदधति वदने मुरारेः प्रेमद्रव प्रणिहितानि गदा गदानि मालादृशोर्मधुकरीव महोद्बलेय सा मे श्रियं दिशतु सागरसम्भवायाः आमीडिदाक्षमधिगम्य मुदा मुकुन्दम् आनन्दगन्धमनिमेषमनङ्गतन्द्रम् आकेकरस्थितिकनीनिकपक्ष्मरेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्कनायाः बाह्वन्तरे मधुजितश्रुतकौस्तुभेय हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदाळि ललितोरसिकैडभारेः धाराधरे स्फुरदिया तडितङ्कनेव मातुः समस्त जगदां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यबाधि मधुमादिनि मन्मदेन मय्यापदे तदिगमादरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निशीषतु मयि क्षणमीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिराय इष्टाविशिष्टमदयो प्रिययादयात्र दृष्ट्या द्रविष्टपदं सुलभं लभन्ते दृष्टिः प्रकृष्टकमलोदर दीप्तिरिष्टा पुष्टिं कृषीष्ट मम पुष्करविष्टराय तद्यादयानुभवनोऽत्र वीणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्कशिशौ विषण्णे दुष्कर्म घर्ममपनीय शिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः निर्देवदेति गरुडध्वज सुन्दरीति चागम्बरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रभुवनैकगुरोस्तरुण्यै श्रद्धै नमोऽस्तु शुभकर्मफलप्रसूत्यै हृद्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाडीक निवाननायै नमोऽस्तु दुग्धोदधि जन्मभूम्यै नमोऽस्तु सोमामृत सोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुज पीठिकायै नमोऽस्तु भूमण्डल नायिकायै नमोऽस्तु देवादि दयापरायै नमोऽस्तु शार्ङ्गायुध वल्लभायै
देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादि विरर्चितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुहाणि गद्वन्दनानि दुरिदाहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्ग मानसैः स्वां मुरारीं हृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतमांशुगन्धमाल्य शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूदिगरि प्रसीद मह्यम् दिक्कस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारु जलाप्लुतायी प्रातर्नमामि जगदां जननीमशेष लोकादिनाद गृहिणीम् अमृताब्धिपुत्री कमले कमलाक्ष वल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानाम् प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति स्तुतिभिरमि विरल्वगौ त्रयीमयीं त्रिभुवन मातरं रमा गुणादिगा गुरुदर भाग्यभागिन भवन्ति ते भुवि बुध भाविताचय भवन्ति ते भुवि बुध भाविताचय।